वीर्यार्जुनो नाम राजबाहु सहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। सहस्रबाहु सहस्रं महितं सचपं रक्ताम्बरं रक्तकिरीटकुण्डलं चोरादिदुष्टभयनाशम् इष्टदं तं ध्यायेति महाबलविजृम्भितकार्तवीर्यम्। ॐ कार्तवीर्यार्जुनो नाम राजबाहु सहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। सहस्रबाहु सहस्रं महितं सचपं रक्ताम्बरं रक्तकिरीटकुण्डलं चोरादिदुष्टभयनाशम् इष्टदं तं ध्यायेति महाबलविजृम्भितकार्तवीर्यम्। ॐ कार्तवीर्यार्जुनो नाम राजबाहु सहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। सहस्रबाहु सहस्रं महितं सचपं रक्ताम्बरं रक्तकिरीटकुण्डलं चोरादिदुष्टभयनाशम् इष्टदं तं ध्यायेति महाबलविजृम्भितकार्तवीर्यम्। ॐ कार्तवीर्यार्जुनो नाम राजबाहु सहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। सहस्रबाहु सहस्रं महितं सचपं रक्ताम्बरं रक्तकिरीटकुण्डलं चोरादिदुष्टभयनाशम् इष्टदं तं ध्यायेति महाबलविजृम्भितकार्तवीर्यम्। ॐ कार्तवीर्यार्जुनो नाम राजबाहु सहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। सहस्रबाहु सहस्रं महितं सचपं रक्ताम्बरं रक्तकिरीटकुण्डलं चोरादिदुष्टभयनाशम् इष्टदं तं ध्यायेति महाबलविजृम्भितकार्तवीर्यम्। ॐ कार्तवीर्यार्जुनो नाम राजबाहु सहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। सहस्रबाहु सहस्रं महितं सचपं रक्ताम्बरं रक्तकिरीटकुण्डलं चोरादिदुष्टभयनाशम् इष्टदं तं ध्यायेति महाबलविजृम्भितकार्तवीर्यम्। ॐ कार्तवीर्यार्जुनो नाम राजबाहु सहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। सहस्रबाहु सहस्रं महितं सचपं रक्ताम्बरं रक्तकिरीटकुण्डलं चोरादिदुष्टभयनाशम् इष्टदं तं ध्यायेति महाबलविजृम्भितकार्तवीर्यम्। ॐ कार्तवीर्यार्जुनो नाम राजबाहु सहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। सहस्रबाहु सहस्रं महितं सचपं रक्ताम्बरं रक्तकिरीटकुण्डलं चोरादिदुष्टभयनाशम् इष्टदं तं ध्यायेति
महाबलविजुम्पितकार्तवीर्यम्। ॐ कार्तवीर्यार्जुनो नाम राजबाहु सहस्रवान्। तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। सहस्रबाहु सहस्रसंमहितं सचपं रक्ताम्बरं रक्तकिरीटकुण्डलं चोरादिदुष्टभयनाशम् इष्टदं तं ध्यायेति महाबलविजुम्पितकार्तवीर्यम्। ॐ कार्तवीर्यार्जुनो नाम राजबाहु सहस्रवान्। तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। सहस्रबाहु सहस्रसंमहितं सचपं रक्ताम्बरं रक्तकिरीटकुण्डलं चोरादिदुष्टभयनाशम् इष्टदं तं ध्यायेति महाबलविजुम्पितकार्तवीर्यम्। ॐ कार्तवीर्यार्जुनो नाम राजबाहु सहस्रवान्। तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। सहस्रबाहु सहस्रसंमहितं सचपं रक्ताम्बरं रक्तकिरीटकुण्डलं चोरादिदुष्टभयनाशम् इष्टदं तं ध्यायेति महाबलविजुम्पितकार्तवीर्यम्।